ॐ ब्रह्मा मुरारेस्त्रिपुरान्तकारी भानुः शशी भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु सर्वे ग्रहाः शान्तिकरा भवन्तु। अब आप सुनिएगा द्वितीय श्लोक। ओम सूर्यः सौर्यमतेन्दुरुच्च पदवे सन्मङ्गलं मङ्गला सदबोध्यं च बुधो गुरुश्च गुरुतां शुक्रः सुखं संसने राहुर्बाहुबलं करोतु सततं केतुः कुलस्योन्नते नित्यं प्रीतिकरा भवन्तु मम ते सर्वेऽनुकूला गृहा सर्वे प्रसन्ना गृहा।